श्री दुर्गा देव्यै नमः। अथ कीलकम्। नमश्चंडिकायै विशुद्ध ज्ञान देहाय त्रिवेदी दिव्य चक्षुषे श्रेय प्राप्ति निमित्ताय नमः सौमार्दिदारिणे सर्वदेवी पठेद्यस्तु मंत्राणामपि कीलकम् सोऽविक्षेम वाप्नोति सततं जप तत्परः सिद्धनुच्चाटनादीनि वस्तूनि सकलान्नपि एतेन स्तुतान् देवी स्तोत्र वृंदेन सिद्ध्यति न मंत्रो नौषधम तत्र न किंचिदपि विद्यते बिना जाप्येन सिद्ध्येत सर्वमुच्चाटनादिकम् समग्राण्यपि सन्ति लोके शंका विमंगरः कृत्वा निमन्त्रयामास सर्वमेवमिदं शुभम् स्तोत्रं वै चण्डिकायास्तु तञ्च गुप्तं चकारसः समाप्नोति च पुण्येनां तां यथावन्निमन्त्रणां सोऽपिचेम आप्नोति सर्वमेतन्न संशयः कृष्णायां वा चतुर्दश्याम् अष्टम्यां वा समाहितः ददाति प्रतिगृह्णाति नान्यतेषा प्रसीदति इत्थं रूपेण कीलेन महादेवेन कीलितं स एव क्षेम वाप्नोति सदा जपत्वा न संशयः यो निष्कलां विदायिनां नित्यं जपत् संस्कृतं स सिद्धः स गणोऽसोऽपि गन्धर्वो जायते नरः न चैवाप्तदस्तस्य भयं क्वापि जायते नापं मृत्युवशं जाति मृतो मोक्षमाप्नुयात् ज्ञात्वा प्रारब्धं कुर्वीत यः कुर्वाणो विनश्यति ततो ज्ञात्यैव सम्पन्नमिदं प्रारभ्यते जनैः सव्याज्ञात् च यत्किञ्चित् दृश्यते ललना जनैः तत्सर्वं तत्प्रसादेन तेन जाप्यमिदं शुभं शनैस्तु जप्यमानेन स्तोत्रे सम्पत्तिरुच्यकैः भवत्येव समग्रापि तथा प्रारभ्यमेव तत् ऐश्वर्यं तत्प्रसादेन सौभाग्यारोग्य संपदा शत्रुहानि परो मोक्षः स्तूयते सा किं जनैः प्रथमं पठते दिव्याय अग्रे भूत्वा शुचिस्तथा कीलकेयं समाख्याता पश्चात् सप्ततिस्तुते निष्कीलकं ततः कृत्वा ख्याता निष्कीलकारणात् देव्याश्चै महाभक्त्या तेनाभीष्टफला भवेत् इति कीलकस्तोत्रं श्री दुर्गार्पणमस्तु श्री दुर्गार्पणमस्तु श्री दुर्गार्पणमस्तु।